दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोवतु दीनबन्धुं कृपासिन्धुं सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोवतु सर्वानर्थहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मर्तृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामि सनोवतु जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामि स नोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवेत्